इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका मुदिता वेतालः राज्यसभायाम् अद्य राष्ट्रपतेः अभिभाषणस्य धन्यवाद प्रस्तावम् अवलम्ब्य चर्चा लोकसभा कार्यजातं सायं सप्तवादनं यावत् स्थगितम् केन्द्रप्रशासनेन पूर्णपिधानावसरे उत्पादने संजात न्यूनतां पूरयितुं यन्त्रागारेषु कार्यावधौ वृद्धि सम्बद्धः राज्यप्रशासनानां प्रस्तावः निराकृतः एशियायाः बृहत्तमा एरो इंडिया इत्याख्या प्रदर्शनी अद्य रक्षामन्त्रिणा राजनाथ सिंहेन बेंगलुरू नगरे समुद्घाटिता अपि च भारतं जगति प्रथमं राष्ट्रं संवृत्तं यत्र 40 लक्षाधिक जनेभ्यः कोविड सूच्यौषधं प्रदत्तम् कोरोना महामार्याः प्रति संघर्षे देशः ऐक्यभावनया युध्यते भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु मुखावरकं सन्धारयन्तु सामाजिकदौर्यं परिपालयन्तु पाणिपादं च यथासमयं प्रक्षालयन्तु अथ वार्ताः विस्तरेण राज्यसभायाम् अद्य राष्ट्रपतेः अभिभाषणस्य धन्यवाद प्रस्तावम् अवलम्ब्य चर्चा समारब्धा एतदर्थं प्रश्नकालः स्थगितः चर्चां सहभागितां कुर्वन् विपक्षिदलानि कृषकाणां विरोध प्रदर्शनमालक्ष्य कृषि सम्बद्धानां विधेयकानां निरस्तीकरणं याचितवन्ति विपक्षिदलैः प्रोक्तं यत् कृषकान् विरुध्य संघर्षः नास्ति उचितः विपक्षिदलस्य नेता गुलाम नबी आजादः अवोचत् यत् कृषि विधेयकानि संसदः स्थायि समितिं प्रति प्रैषयिष्यत् चेत् सुष्ठु समाधानं समागमिष्यत् अत्रान्तरे गणतन्त्र दिवसावसरे कृषकान्दोलनावधौ रक्तदुर्गे घटिता घटना विनन्दिता प्रोक्तं घटनायां संलिप्तानां विरोधे कठोरादपि कठोराचरणं भवेत् युगपदेव अमुना सांसदं शशिथरूरं अथ कतिपय पत्रकार कर्मिणः विरुध्य देशद्रोह प्रकरणस्य पञ्जीकरण विषयम् अधिकृत्य प्रशासनम् आलोचितम् अन्येपि सांसदाः उक्त घटनायाः निन्दां कुर्वन् उच्चतम न्यायालयेन घटनायाः अन्वीक्षणार्थम् अभियाचितवन्तः अपरत्र कृषि विधेयकत्रयं विरुध्य लोकसभा सांसदैः कृतकोलाहल कारणात् लोकसभायां कार्यजातं सायं सप्तवादनं यावत् स्थगितम् आम आदमी पार्टीति दलस्य त्रयः सांसदाः बलात् राज्यसभायाः बहिः प्रेषितवन्तः एते राज्यसभायाः कार्यजातस्य रोधनाय निलम्बिताः आसन् अवधेयमस्ति यत् राष्ट्रपतेः अभिभाषणे धन्यवाद प्रस्तावे राज्यसभायां चर्चावधौ त्रयोऽपि ते उक्ताः सांसदाः कृषि विधेयकं विरुध्य प्रथमं कोलाहलं समाचरन्तः आसन् अनन्तरं सभामध्ये अपि समागतवन्तः सभापतिना वारं वारं स्वस्थाने प्रत्यावर्तनाय ते निवेदिताः नैवं अनुपालने सति सांसदान् विरुध्य राज्यसभायाः निलम्बनादेशः प्रदत्तः सभापतिना एम वेंकैया नायडुना केन्द्रप्रशासनेन पूर्णपिधानावसरे उत्पादने संजात न्यूनतां पूरयितुं यन्त्रागारेषु कार्यावधौ वृद्धि सम्बद्धः राज्यप्रशासनानां प्रस्तावः निराकृतः श्रममन्त्री संतोष गंगवारः अद्य राज्यसभायाम् एकस्मिन् लिखितोत्तरे प्रवोचत् यत् अनेन गताशताब्दस्य 48 वर्षस्य यन्त्रागार अधिनियमस्य वर्तमान प्रावधानेषु संशोधनाय राज्येभ्यः विधेयकानि प्राप्तानि परं मन्त्रालयेन एतेषु प्रस्तावेषु सहमतिः नैव प्रदत्ता एशियायाः बृहत्तमा एरो इंडिया इत्याख्या प्रदर्शनी अद्य रक्षामन्त्रिणा राजनाथ सिंहेन समुद्घाटिता इयं प्रदर्शनी बेंगलुरू नगरे समायोजितास्ति अत्रावसरे कर्णाटकस्य मुख्यमंत्री बीएस येदियुरप्पा केन्द्रीयमंत्री डीवी सदानन्दगौडा सेनात्रयस्य प्रमुखाः
रक्षोत्पादन विभागस्य वरिष्ठ अधिकारिणश्च समुपस्थिताः अवर्तन्त। कार्यक्रमं सम्बोधयन् रक्षामन्त्री राजनाथ सिंहः स्वदेशे निर्मितानां शस्त्राणां संवर्धमान आपूर्तेः उल्लेखं व्यदधात्। रक्षामन्त्रिणा सममेव देशे नागरिक उड्डयन क्षेत्रस्य विवर्धमानम् अभियाचनम् आलक्ष्य एतत् सम्बद्धानि संस्थानानि विशेषज्ञाः कार्यकर्तारश्च आमन्त्रितानि। तेनोक्तं यत् उद्योग जगतः सम्बद्धानां कार्याणां सुचारू संचालन विषये भारतं साम्प्रतं 63वं स्थानं भजते। श्रीराजनाथसिंहः भारते समारप्स्यमानाय विनिर्माण संयंत्र कार्यक्रमाय भारती समवायैः समं सम्मिल्य कार्याचरणाय निवेशकान् समाह्वयत्। रक्षामन्त्री सबलं समुदीरितवान् यत् मेक इन इंडिया उपक्रमः साम्प्रतं मेक फॉर द वर्ल्ड अर्थात विश्वाय निर्माण यात्रा विद्यते। अपि च अमुना उक्तं यत् च भारतं निज क्षेत्रीय अखण्डतायाः सुरक्षां सुदृढतया कर्तुं क्षमम् अस्ति। सीम्नी भूमि सम्बद्धं न कथमपि परिवर्तनं सहिष्यते। आतंकी गतिविधिनां च कठोरं प्रत्युत्तरं प्रदास्यते। अत्रावसरे प्रधानमन्त्री श्री नरेन्द्र मोदी न्यगादीत् यत् रक्षा एरोस्पेस इति क्षेत्रे भारते असीमिता शक्तिः विद्यते। ट्वीट सन्देशे प्रधानमन्त्री अलिखत् यत् उक्त क्षेत्रे सम्भूय कार्यक्षरणस्य अद्भुतः अयं मञ्चः वर्तते। संस्कृत वार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयं आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एयर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारतं कोविड 19 महामारीं विरुध्य संघर्षे कीर्तिमानं स्थापयति। भारतं जगति प्रथमं राष्ट्रं संवृत्तं यत्र 40 लक्षाधिक जनेभ्यः कोविड सूच्यौषधं प्रदत्तम्। भारतेन कीर्तिमानमिदं केवलं 18 दिनेषु एव प्राप्तम्। कोविड संक्रमणात् स्वास्थ्य लाभमितौ अनुदिनं परिष्कारो दृश्यते। उपचर्यमाणानां रोगिणाम् अपि न्यूनताम् उपैति। अवधेयं यत् फरवरी मासस्य प्रथमे दिने भारतं 5 राष्ट्रेषु अविदित्त, यत्र सूच्यौषध कार्यक्रमः त्वरया विधीयते। विगते अहोरात्रे 14 राज्येषु केन्द्रशासित प्रदेशेषु च संक्रमणात् कोऽपि जनः नैव मृतः। देशे अद्यावधि 38,141,00,000 लाभार्थिनः सूच्यौषधेन लाभान्विताः जाताः। स्वास्थ्य मन्त्रालयानुसारं विगते अहोरात्रावधौ 88,000+ संख्याकेभ्यः जनेभ्यः कोरोना सूच्यौषधं प्रदत्तम्। एतदतिरिच्य राष्ट्रे महामार्याः आरोग्यम् आप्तवतां प्रतिशतता इदानीं 97.08 परिमिता विद्यते। विगतासु 24 होरासु भूयोपि 14,000 संक्रमणग्रस्ताः रोगिणः स्वास्थ्यलाभं प्राप्तवन्तः। मन्त्रालयानुगुणं साम्प्रतं यावत् 4,01,00,000+ विषाणोः पीडिताः जनाः प्रागेव स्वस्थीभूताः। वर्तमान समये विषाणु पीडितानां सक्रिया संख्या 57,60,000+ वर्तते। महाराष्ट्रस्य वर्धा जनपदे उत्तम ग्लावा लौह संयंत्रे विस्फोट कारणात् 35 श्रमिकाः व्रणिताः सूच्यन्ते। श्रमिकैः सूचितं यत् द्रवित ऊष्म पदार्थेन ते व्रणिताः। विस्फोटस्य कारणम् इदानीं नैव ज्ञातम्। व्रणितेषु 6 श्रमिकाणां स्थितिः गभीरा वर्तते। इति वार्ताः।